श्री वरमहालक्ष्मीदेव्यै नमः। श्री लक्ष्मी अष्टोत्तरशतनामावळि। ॐ बडवाग्निशिखावक्त्रायै नमः। ॐ महाकबलतर्पणायै नमः। ॐ महाभूतायै नमः। ॐ महादर्पायै नमः। ॐ महासारायै नमः। ॐ महाक्रतवे नमः। ॐ पञ्चभूतायै नमः। ॐ महाग्रासायै नमः। ॐ पञ्चभूतादिदेवतायै नमः। ॐ सर्वप्रमाणायै नमः। ॐ सम्पत्तये नमः। ॐ सर्वरोगप्रतिक्रियायै नमः। ॐ ब्रह्माण्डान्तर्बहिष्वाप्तायै नमः। ॐ विष्णुवक्षो विभूषणायै नमः। ॐ साङ्कर्ये नमः। ॐ विधिवक्रस्तायै नमः। ॐ प्रवरायै नमः। ॐ हेतुक्ये नमः। ॐ वरहेतुक्ये नमः। ॐ हेममालायै नमः। ॐ शिखामालायै नमः। ॐ त्रिशिखायै नमः। ॐ पञ्चलोचनायै नमः। ॐ सर्वागमायै नमः। ॐ सदाचारायै नमः। ॐ मर्यादायै नमः। ॐ यातुवञ्जन्ये नमः। ॐ पुण्यश्लोकप्रबन्धाध्यायै नमः। ॐ सर्वान्तर्यामिरूपिण्यै नमः। ॐ सामगानसमाराध्यायै नमः। ॐ श्रोत्रकर्णरसायनायै नमः। ॐ जीवलोकैकजीवात्मने नमः। ॐ भद्रोदारविलोकानायै नमः। ॐ तटित्कोटिसत्कान्त्यै नमः। ॐ तरुण्ये नमः। ॐ हरिसुन्दर्यै नमः। ॐ मीननेत्रायै नमः। ॐ इन्द्राक्ष्यै नमः। ॐ विशालाक्ष्यै नमः। ॐ स्वमङ्गलाय नमः। ॐ सर्वमङ्गलसम्पन्नायै नमः। ॐ साक्षान्मङ्गलदेवतायै नमः। ॐ देहहृद्दीपिकायै नमः। ॐ दीप्तये नमः। ॐ जिह्वप्राप प्रणाशिन्यै नमः। ॐ अर्धचन्द्रोल्ल सन्दंष्ट्राय नमः। ॐ यज्ञवाटिविलासिन्यै नमः। ॐ महादुर्गाय नमः। ॐ महोत्साहाय नमः। ॐ महादेवबलोदयाय नमः। ॐ डाकिनीद्याय नमः। ॐ साकिनीद्याय नमः। ॐ साकिनीद्याय नमः। ॐ समस्तजुषे नमः। ॐ निरङ्कुशाय नमः। ॐ नाकिवन्द्याय नमः। ॐ षडाधारादिदेवताय नमः। ॐ भुवनज्ञानश्रेणये नमः। ॐ भुवनाकारवल्लर्ये नमः। ॐ शाश्वत्यै नमः। ॐ शाश्वताकाराय नमः। ॐ लोकानुग्रहकारिण्ये नमः। ॐ सारस्ये नमः। ॐ मानस्ये नमः। ॐ हंस्ये नमः। ॐ हंसलोकप्रदायिन्ये नमः। ॐ चिन्मुद्रालङ्कृतकराय नमः। ॐ कोटिसूर्यसमप्रभाय नमः। ॐ सुखप्राणिशिरोरेखायै नमः। ॐ सददृष्टप्रदायिन्यै नमः। ॐ सर्वसाङ्कर्यदोषज्ञे नमः। ॐ ग्रहोपद्रवनाशिन्यै नमः। ॐ क्षुद्रजन्तुभयज्ञे नमः। ॐ विषरोगादिभञ्जन्यै नमः। ॐ सदा शान्तायै नमः। ॐ सदा शुद्धायै नमः। ॐ गृहछिद्रनिवारिण्यै नमः। ॐ कलिदोषप्रशमन्यै नमः। ॐ कोलाहलपरिस्थिताय नमः। ॐ गौर्यै नमः। ॐ लाक्षणिक्यै नमः। ॐ मुख्याय नमः। ॐ जगन्याकृतिवर्जिताय नमः। ॐ मायायै नमः। ॐ अविद्यायै नमः। ॐ मूलभूताय नमः। ॐ वासव्ये नमः। ॐ विष्णुचेतनाय नमः। ॐ वादिन्ये नमः। ॐ वसुरूपाय नमः। ॐ वसुरत्नपरिच्छदाय नमः। ॐ छान्दस्ये नमः। ॐ चन्द्रहृदयाय नमः। ॐ मन्त्रस्वच्छन्दभैरव्ये नमः। ॐ वनमालाय नमः। ॐ वैजयन्त्यै नमः। ॐ पञ्चदिव्यायुधात्मिकाय नमः। ॐ पीताम्बरमये नमः। ॐ चञ्चकौस्तुभाय नमः। ॐ हरिकामिन्ये नमः। ॐ नित्याय नमः। ॐ तद्याय नमः। ॐ रमायै नमः। ॐ कामाय नमः। ॐ रामाय नमः। ॐ रमण्ये नमः। ॐ मृत्युभञ्जन्ये नमः। ज्येष्ठाय नमः। ॐ काष्ठाय नमः। ॐ धनिष्ठान्ताय नमः। ॐ सर्वाङ्ग्ये नमः। ॐ निर्गुणप्रयप्रियायै नमः। ॐ मैत्रेयै नमः। ॐ मित्रवृन्दायै नमः। ॐ शेष्यशेषकराळ कलाशयाय नमः। ॐ वाराणसीवासनभ्याय नमः। ॐ आर्यावर्तजनस्तुताय नमः। जगदुत्पत्तिसंसार संहारत्राय कारणाय नमः। ॐ अम्बायै नमः। विष्णुसर्वस्वायै नमः। महेश्वर्यै नमः। ॐ सर्वलोकानां जनन्यै नमः। ॐ पुण्यमूर्तये नमः। ॐ सिद्धलक्ष्म्यै नमः। महाकाल्यै नमः। महालक्ष्म्यै नमः। ॐ ऐं प्रीं श्रीमात्रे नमः। यदक्षरं पदभ्रष्टं मात्राहीनं तु यद् तत्सर्वं क्षम्यतां देवदेवी वरलक्ष्मी श्रीमन्नारायण नमोऽस्तु ते।